नमस्कारः मित्राणि, संस्कृतव्लाग् मध्ये भवतां स्वागतं। संक्रान्ति उत्सवः नाम आदौ रङ्गवल्ली स्मर्यते। बालिकानां महिलानां च अभीष्टं कार्यं रङ्गवल्ल्याः रचनम्। आवर्षं मम माता रङ्गवल्लीं रचयति, परन्तु अहम् अस्य दिनस्य प्रतीक्षां करोमि। कथमस्ति मम रङ्गवल्ली? सर्वादौ भोगि उत्सवः क्रियते। तस्मिन् दिने प्रातरुत्थाय वयम् अग्निदाहं स्वीकुर्मः। अस्माकं जीवने नूतनकान्तिः आगच्छेत् इति धिया क्रियते। भोगिदाहाय सर्वाः भगिन्यः आगताः। अनन्तरम् अस्माकं ग्रामे विद्यमान नागमुनीश्वरदेवालयं गतवती। मम प्रियभगिनीभिः सह परिवारजनैः सह पर्वदिने अत्र आगमनं मनोहरम् आसीत्। पर्वततः ग्रामम् एकवारम् एवं दृष्ट्वा अतीव सन्तुष्टा। देवालयस्य वातावरणम् अत्रस्थसौन्दर्यं भवन्तः एव द्रष्टुं शक्नुवन्ति। दृश्यमिदम् अत्यन्तं रोचते खलु? तदनन्तरं तत्रस्थ कामधेनोः पूजां कृतवती। पितृव्या देवस्य नैवेद्याय पोङ्गल् अर्थात् क्षीरान्नस्य निर्माणं कृतवती। अस्मिन् दिने क्षीरान्नं कुर्वन्ति। एवमेव वयं सर्वाः भगिन्यः पूजायाः सिद्धतां कृतवत्यः। तदनन्तरम् अभिषेकपूजार्थं वयं सर्वाः अपि मन्दिरे उपस्थिताः। अत्रस्थब्राह्मणः सुचारुतया सर्वैः सह अभिषेकं कारितवान्। श्रद्धया सर्वेपि पूजां कृतवन्तः। पूजायाः अनन्तरं प्रसादेन सह भोगि उत्सवस्य विशेष अन्नं मुद्गान्नं, तेन सह अवलेहः, स्वल्पं भोजनमिव परिवेश्य सर्वेषां कृते दत्तवत्यौ। एवं सर्वेपि वयं मिलित्वा भोजनं कृतवन्तः। एषः अनुभूतिः अत्यन्तम् अद्भुतम् आसीत्। सर्वैः सह भोजनं कृत्वा तदनन्तरं छायाचित्रं स्वीकृत्य वयं गृहं प्रस्थिताः। रात्रौ ग्रामे रङ्गवल्ल्याः स्पर्धा आयोजिता आसीत्। न केवलम् अस्माकं ग्रामे, अपि तु संक्रान्ति उत्सवे सर्वत्र आन्ध्रप्रदेशे रङ्गवल्ल्याः स्पर्धाः आयोज्यन्ते। पर्वदिने एतादृशकोलाहलेन उत्सवस्य सौन्दर्यं वर्धते खलु? सर्वेपि बालाः, युवकाः, युवत्यः, वृद्धाः स्पर्धां द्रष्टुम् आगतवन्तः। अत्र पुरस्कारत्रयं दत्तवन्तः। एतस्याः रङ्गवल्ल्याः निमित्तं प्रथमः पुरस्कारः प्राप्तः। एवमेव एतस्याः रङ्गवल्ल्याः द्वितीयः पुरस्कारः प्राप्तः। एवम् अन्तिमः पुरस्कारः अत्र तृतीयः पुरस्कारः प्राप्तः। तदनन्तरं बालानां कृते क्रीडाः आयोजिताः। जानन्ति वा, यत्र एते बालाः क्रीडन्ति, वयम् अस्माकं बाल्ये मित्रैः सह अत्रैव क्रीडन्तः आस्म। तच्चित्रं दृष्ट्वा वयं सर्वेपि अतीव सन्तुष्टाः। बालानाम् उत्साहवर्धनाय तेषां कृते तदनन्तरं पुस्तकानि, लेखन्यः एवं रूपेण पुरस्कारमपि दत्तवन्तः। पश्यन्तु, अत्यन्तम् उत्साहेन ते क्रीडन्ति। कस्य विजयः भवति इति पश्यामः। अन्तिमपर्याये गौतमः विजयं प्राप्तवान्। एतादृशकोलाहलेन भोगिदिवसः समाप्तः। एवं मकरसङ्क्रान्तिदिने प्रातः वयं यष्टिमाचरामः। मकरसङ्क्रान्तितः उत्तरायणस्य आरम्भः भवति। अद्य मम अनुजायाः प्रथमसङ्क्रान्ति उत्सवः विवाहानन्तरम्, अतः मम अनुजा एवं देवरश्च मिलित्वा अत्र यजमानिरूपेण आस्तां। तैः सह वयं सर्वेपि परिवारजनाः विशेष आहुतिभिः यज्ञम् आचरितवन्तः। मकरसङ्क्रान्तिदिने तिलेन स्नानं, तिलैः यज्ञम् एतद् विशिष्टं वर्तते। वयमपि अत्र तिलैः मिष्टान्नेन च विशेषहोमं कृतवन्तः। अनन्तरं गृहे पाककार्यम् अवश्यं भवति। पर्वदिनमस्ति, अतः मम माता, अनुजा, अहं च मिलित्वा पक्ववटिकाः कृतवत्यः। पर्वदिने एतादृश पक्ववटिकाः भवन्ति एव।
एवं च सङ्क्रान्तिदिने सर्वेपि गृहिण्यः स्वपरिवारजनानां कृते एतादृशखाद्यपदार्थानि कुर्वन्ति एव। भवतां सङ्क्रान्ति उत्सवः कथम् अभवत्? भवन्तः अपि स्वपरिवारजनैः सह उत्सवं सम्यक् आचरितवन्तः इति भावयामि। एवं मम व्लाग् कथमस्ति इति सूचयन्तु। सर्वेषां कृते धन्यवादाः।